श्रीगुरुभ्यो नमः। हरि ओम। श्रीरामाष्टकम्। श्रीराम जय राम जय जय राम। श्रीराम जय राम जय जय राम। भजे विशेषसुन्दरं समस्तपापखण्डनं स्वभक्तचित्तरञ्जनं सदैव राममध्वयम् जटाकलापशोभितं समस्तपापनाशकम् स्वभक्तभीतिभञ्जनं भजेह राममद्वयम् निजस्वरूपबोधकं कृपाकरं भवापहम् समं शिवं निरञ्जनं भजेह राममद्वयम् सदा प्रपञ्चकल्पितं ह्यनामरूपवास्तवम् निराकृतिं निरामयं भजेह राममद्वयम् निष्प्रपञ्चनिर्विकल्पनिर्मलं निरामयम् चिदेकरूपसन्ततं भजेह राममद्वयम् भवाब्धिपोतरूपकं ह्यशेषदेहकल्पितम् गुणाकरं कृपाकरं भजेह राममद्वयम् महासुवाक्यबोधकैर्विराजमानवाक्पदैः परञ्च ब्रह्मव्यापकं भजेह राममद्वयम् शिवप्रदं सुखप्रदं भवच्चिदं भ्रमापहम् विराजमानदैशिकं भजेह राममद्वयम् रामाष्टकं पठति यः सुखदं सुपुण्यं व्यासेन भाषमिदं शृणुते मनुष्यः विद्यां श्रियं विपुलसौख्यमनन्तकीर्तिं सप्राप्य देहविलये लभते च मोक्षम्। इति श्रीव्यासप्रोक्त श्रीरामाष्टकम्। श्रीराम जय राम जय जय राम। श्रीराम जय राम जय जय राम।